मूडव दशकम् भक्तिस्वरूपवर्णनम् भक्तिकै प्रार्थना पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कदयन्तो गुणकदा चरन्तो ये भक्ता स्तयि कलु रमं ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषिता गद क्लिष्टम् कष्टम् तव चरण अनासक्तम् चित्तम् भवति बत विष्णो कुरु दयाम् भवत्पादाम्भोज स्मरण नाम निवहान् अहम् गायम् गायम् कुहच न विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यम् तनुभृताम् मदीय क्लेशौघ प्रशमन दशा नाम कियती न ना के के लोकेऽस्मिन् शोका भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधे मुनि प्रौढारुढा जगति खलु गूढात्मगतयो भवत्पादाम्भोज स्मरणविरुजो नारदमुकाः चरन्ति सस्वैरं सतत परिनिर्भात परचेत् सदानन्दाद्वैता प्रसर परिमग्ना किमपरम् भवद्भक्तिः पीता भवतु मम सैव प्रसमयेत् अशेषक्लेसौघम् न खलु हृदि सन्देह कणिका न चेद्व्यासस्योक्तिः स्तव च वचनम् नैगमवचो भवेन्निद्यारध्या पुरुष भवद्भक्तिस्तावत् प्रमुख मधुरा त्वद्गुणरसात् किमाप्यारुढा चेत् पुनश्चां ते स्वान्ते महानन्दाद्वैतं दिशति किमत् प्राध्यमपरम् विधूय क्लेशान्मे गुरुचरणयुग्मं द्रुतरसं भवत् क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्या लोके नयन पादतुलसी परिग्राणे ग्राणम् श्रवणमपि ते चारुचरिते प्रभूता दिव्याधि प्रसभचलिते मामक हृदि त्वदीयं दद्रूपम् परमरसचिद्रूपमुदयात् उदं च द्रो मांसो यदा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहादिशा त्वयि खलु परां चोपि सुखिनः भवत् सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा वरदगदभारं प्रशमयन् भवद्भक्तो तं सं झटिति कुरु मां कंसदमन किमूर्तैर् किमुक्तैर्भूयोभिः स्तव हि करुणायावदुदियात् यावदुदयात् अहं तावदेव प्रहितविविधार्थप्रलपितः पुरः क्लुप्ते पादे वरद तव नेष्यामि दिवसान् यदा शेक्तिः व्यक्तं नदी सेवा विरचयन् नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मीनारायण नारायण गोविन्द